मन्त्रम् पूर्णचन्द्रनिभानना जननी सर्वलोकानां महालक्ष्मीः हरिप्रिया सर्वपापहरास्तैव प्रारब्धस्यापि कर्मणः सम्भृतो दुःक्षमासैव सर्वसम्पत्प्रधायिनी तस्या व्यूहप्रभेदास्तु लक्ष्मी सर्वपापप्रणासिनी तत्र या व्यूहलक्ष्मी मुग्धाः कारुण्यविग्रहा अनायेन सह लक्ष्मीः सर्वपापप्रणासिनी सर्वैश्वर्यप्रदा नित्यं तस्या मन्त्रमिमं शृणु वेदादिमायायै मात्रे च लक्ष्मीनधिपदं वदेत् परमेति पदं चोक्त्रा लक्ष्म्या इति पदं ततः विष्णुवक्षः स्यातौ माया श्रीतारिका ततः वह्निजायान्तमन्त्रोऽयम् अभीष्टार्धसुदासुरद्रुधमः द्विभुजा व्यूहलक्ष्मी स्यातौ बद्धपद्मासनप्रिया श्रीनिवासाङ्गमध्यस्था सुतरां केशवप्रिया तामेन शरणं गच्छ सर्वभावेन सर्वतम् इति श्रीमन्त्रम् उपादिश्य दृतेशेन कुचित्रतौ वेदादिमायायै मात्रे च लक्ष्मे नतिपदं वधेत् परमेति पदं चोक्त्रा लक्ष्म्या इति पदं ततः विष्णुवक्षहस्तितायै सा तौ माया श्रीतारिका ततः वह्निजायान्तमन्त्रोऽयम् अभीष्टार्थनुसुरुद्रुमः व्यूहलक्ष्मीमहामन्त्रं बीजाक्षरसहितम् ॐ श्रीं ॐ नमः परमलक्ष्मी विष्णुवक्षस्थितायै रमायै आश्रिततारकाय नमो वह्निजाय नमः ॐ श्रीं ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाय आश्रितश्रीकराय नमो वह्निजाय नमः ॐ श्री ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाय आश्रिततारकायै नमो वह्निजाय नमः ॐ श्री ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाय आश्रिततारकायै नमो वह्निजाय नमो नमः ॐ श्रीं ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाये आश्रितश्रीकराये नमो वह्निजाय नमः ॐ श्री ॐ नमः परमलक्ष्मी विष्णुवक्षस्थितायै रमाय आश्रिततारकाय ता नमो वह्निजाय नमः ॐ श्री ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाय आश्रिततारकायै ता नमो वक्निजाय नमो नमः ॐ श्रीं ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाय आश्रितश्रीकराय नमो वह्निजायै नमः ॐ श्री ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाय आश्रिततारकायै नमो वह्निजाय नमः ॐ श्री ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाये आश्रिततारकाय नमो वह्निजाय नमो नमः ॐ श्रीं ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाये आश्रितश्रीकराये नमो वह्निजाय नमः ॐ श्री ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाय आश्रिततारकाय नमो वक्निजायै नमः ॐ श्री ॐ नमः परमलक्ष्मी विष्णुवक्षस्थिताय रमाय आश्रिततारकायै नमो वक्निजाय नमो नमः